प्राच्यां रक्षतु मे तारा कामरूपे निवासिनी। आग्नेयां षोडशी पातु याम्यां धूमावती स्वयं। नैऋत्यां भैरवी पातु वारुण्यां भुवनेश्वरी। वायव्यां सततं पातु छिन्नमस्ता महेश्वरी। कौबेर्यां पातु मे देवी श्रीविद्या बगलामुखी। ऐशान्यां पातु मे नित्यं महात्रिपुरसुन्दरी। ऊर्ध्वं रक्षतु मे विद्या मातङ्गी पीठवासिनी। सर्वतः पातु मे नित्यं कामाख्या कालिका स्वयं। ब्रह्मरूपा महाविद्या सर्वविद्यामयी स्वयं। शीर्षे रक्षतु मे दुर्गा भालं श्रीभवगेहिनी। त्रिपुरा भ्रूयुगे पातु शर्वाणी पातु नासिकां। चक्षुषी चण्डिका पातु श्रोत्रे नीले सरस्वती। मुखं सौम्ये मुखी पातु ग्रीवां रक्षतु पार्वती। जिह्वां रक्षतु मे देवी जिह्वा ललनभीषणा। वाग्देवी वदनं पातु वक्षः पातु महेश्वरी। बाहु महाभुजा पातु काराङ्गुलिः सुरेश्वरी। उग्रतारा महादेवी जङ्घोरु परिरक्षतु। उग्रतारा गुदं मुष्कं च मेढ्रं च नाभिं च सुरसुन्दरी। पादाङ्गुलिः सदा पातु भवानी त्रिदशेश्वरी। रक्तमांसा स्थितिं मज्जादीन् पातु देवी सवासना। महाभयेषु घोरेषु महाभयनिवारिणी पातु देवी महामाया कामाख्या पीठवासिनी। भस्माचलगता दिव्य सिंहासने कृताश्रया पातु श्रीकालिका देवी सर्वोत्पातेषु सर्वदा। रक्षाहीनं तु यत्स्थानं कवचेनामपि वर्जितं तत्सर्वं सर्वदा पातु सर्वरक्षणकारिणी। ॐ प्राच्यां रक्षतु मे तारा कामरूपे निवासिनी। आग्नेयां षोडशी पातु याम्यां धूमावती स्वयं। नैऋत्यां भैरवी पातु वारुण्यां भुवनेश्वरी। वायव्यां सततं पातु छिन्नमस्ता महेश्वरी। कौबेर्यां पातु मे देवी श्रीविद्या बगलामुखी। ऐशान्यां पातु मे नित्यं महात्रिपुरसुन्दरी। ऊर्ध्वं रक्षतु मे विद्या मातङ्गी पीठवासिनी। सर्वतः पातु मे नित्यं कामाख्या कालिका स्वयं। ब्रह्मरूपा महाविद्या सर्वविद्यामयी स्वयं। शीर्षे रक्षतु मे दुर्गा भालं श्रीभवगेहिनी। त्रिपुरा भ्रूयुगे पातु शर्वाणी पातु नासिकां। चक्षुषी चण्डिका पातु श्रोत्रे नीले सरस्वती। मुखं सौम्ये मुखी पातु ग्रीवां रक्षतु पार्वती। जिह्वां रक्षतु मे देवी जिह्वा ललनभीषणा। वाग्देवी वदनं पातु वक्षः पातु महेश्वरी। बाहु महाभुजा पातु काराङ्गुलिः सुरेश्वरी। उग्रतारा महादेवी जङ्घोरु परिरक्षतु। उग्रतारा गुदं मुष्कं च मेढ्रं च नाभिं च सुरसुन्दरी। पादाङ्गुलिः सदा पातु भवानी त्रिदशेश्वरी। रक्तमांसा स्थितिं मज्जादीन् पातु देवी सवासना। महाभयेषु घोरेषु महाभयनिवारिणी पातु देवी महामाया कामाख्या पीठवासिनी। भस्माचलगता दिव्य सिंहासने कृताश्रया पातु श्रीकालिका देवी सर्वोत्पातेषु सर्वदा। रक्षाहीनं तु यत्स्थानं कवचेनामपि वर्जितं तत्सर्वं सर्वदा पातु सर्वरक्षणकारिणी। ॐ प्राच्यां रक्षतु मे तारा कामरूपे निवासिनी। आग्नेयां षोडशी पातु याम्यां धूमावती स्वयं। नैऋत्यां भैरवी पातु वारुण्यां भुवनेश्वरी। वायव्यां सततं पातु छिन्नमस्ता महेश्वरी। कौबेर्यां पातु मे देवी श्रीविद्या बगलामुखी। ऐशान्यां पातु मे नित्यं महात्रिपुरसुन्दरी। ऊर्ध्वं रक्षतु मे विद्या मातङ्गी पीठवासिनी। सर्वतः पातु मे नित्यं कामाख्या कालिका स्वयं। ब्रह्मरूपा महाविद्या सर्वविद्यामयी स्वयं। शीर्षे रक्षतु मे दुर्गा भालं श्रीभवगेहिनी। त्रिपुरा भ्रूयुगे पातु शर्वाणी पातु नासिकां। चक्षुषी चण्डिका पातु श्रोत्रे नीले सरस्वती। मुखं सौम्ये मुखी पातु ग्रीवां रक्षतु पार्वती। जिह्वां रक्षतु मे देवी जिह्वा ललनभीषणा। वाग्देवी वदनं पातु वक्षः पातु महेश्वरी। बाहु महाभुजा पातु कराङ्गुलिः सुरेश्वरी। उग्रतारा महादेवी जङ्घोरु परिरक्षतु। उग्रतारा गुदं मुष्कं च मेढ्रं च नाभिं च सुरसुन्दरी। पादाङ्गुलिः सदा पातु भवानी त्रिदशेश्वरी। रक्तमांसा स्थितिं मज्जादीन् पातु देवी सवासना। महाभयेषु घोरेषु महाभयनिवारिणी पातु देवी महामाया कामाख्या पीठवासिनी। भस्माचलगता दिव्य सिंहासनकृताश्रया पातु श्रीकालिका देवी सर्वोत्पातेषु सर्वदा। रक्षाहीनं तु यत्स्थानं कवचेनामपि वर्जितं तत्सर्वं सर्वदा पातु सर्वरक्षणकारिणी। ॐ प्राच्यां रक्षतु मे तारा कामरूपे निवासिनी। आग्नेयां षोडशी पातु यां यां धूमावती स्वयं। नैऋत्यां भैरवी पातु वारुण्यां भुवनेश्वरी। वायव्यां सततं पातु छिन्नमस्ता महेश्वरी। कौबेर्यां पातु मे देवी श्रीविद्या बगलामुखी। ऐशान्यां पातु मे नित्यं महात्रिपुरसुन्दरी। ऊर्ध्वं रक्षतु मे विद्या मातङ्गी पीठवासिनी। सर्वतः पातु मे नित्यं कामाख्या कालिका स्वयं। ब्रह्मरूपा महाविद्या सर्वविद्यामयी स्वयं। शीर्षे रक्षतु मे दुर्गा भालं श्रीभवगेहिनी। त्रिपुरा भ्रूयुगे पातु शर्वाणी पातु नासिकां। चक्षुषी चण्डिका पातु श्रोत्रे नीले सरस्वती। मुखं सौम्ये मुखी पातु ग्रीवां रक्षतु पार्वती। जिह्वां रक्षतु मे देवी जिह्वा ललनभीषणा। वाग्देवी वदनं पातु वक्षः पातु महेश्वरी। बाहु महाभुजा पातु कराङ्गुलिः सुरेश्वरी। उग्रतारा महादेवी जङ्घोरु परिरक्षतु। उग्रतारा गुदं मुष्कं च मेढ्रं च नाभिं च सुरसुन्दरी। पादाङ्गुलिः सदा पातु भवानी त्रिदशेश्वरी। रक्तमांसा स्थितिं मज्जादीन् पातु देवी सवासना। महाभयेषु घोरेषु महाभयनिवारिणी पातु देवी महामाया कामाख्या पीठवासिनी। भस्माचलगता दिव्य सिंहासनकृताश्रया पातु श्रीकालिका देवी सर्वोत्पातेषु सर्वदा। रक्षाहीनं तु यत्स्थानं कवचेनामपि वर्जितं तत्सर्वं सर्वदा पातु सर्वरक्षणकारिणी। ॐ प्राच्यां रक्षतु मे तारा कामरूपे निवासिनी। आग्नेयां षोडशी पातु यां यां धूमावती स्वयं। नैऋत्यां भैरवी पातु वारुण्यां भुवनेश्वरी। वायव्यां सततं पातु छिन्नमस्ता महेश्वरी। कौबेर्यां पातु मे देवी श्रीविद्या बगलामुखी। ऐशान्यां पातु मे नित्यं महात्रिपुरसुन्दरी। ऊर्ध्वं रक्षतु मे विद्या मातङ्गी पीठवासिनी। सर्वतः पातु मे नित्यं कामाख्या कालिका स्वयं। ब्रह्मरूपा महाविद्या सर्वविद्यामयी स्वयं। शीर्षे रक्षतु मे दुर्गा भालं श्रीभवगेहिनी। त्रिपुरा भ्रूयुगे पातु शर्वाणी पातु नासिकां। चक्षुषी चण्डिका पातु श्रोत्रे नीले सरस्वती। मुखं सौम्य मुखी पातु, ग्रीवां रक्षतु पार्वती, जिह्वां रक्षतु मे देवी, जिह्वा ललन भीषणा। वाग्देवी वदनं पातु, वक्षः पातु महेश्वरी, बाहु महाभुजा पातु, कराङ्गुलिः सुरेश्वरी। उग्रतारा महादेवी जङ्घोरुपरि रक्षतु, उग्रतारा गुदं मुष्कं च मेढ्रं च नाभिं च सुरसुन्दरी। पादाङ्गुलिः सदा पातु भवानी त्रिदशेश्वरी, रक्तमांसा स्थितिं मज्जादीन् पातु देवी सवासना। महाभयेषु घोरेषु महाभयनिवारिणी पातु देवी महामाया कामाख्या पीठवासिनी। भस्माचलगता दिव्य सिंहासन कृताश्रया पातु श्रीकालिका देवी सर्वोत्पातेषु सर्वदा। रक्षाहीनं तु यत्स्थानं कवचेनामपि वर्जितं तत्सर्वं सर्वदा पातु सर्वरक्षणकारिणी। इति श्रीदशमहाविद्याकवचं सम्पूर्णम्।